नमः सर्वेभ्यः। रघुवंशस्य 12 सर्गस्य अद्य 16 पाठः। वागर्थाविव सम्पृक्तो वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। आदौ रघुवंशस्य 10 श्लोकान् पठामः। राघवास्त्रविदीर्णानां रावणं प्रतिरक्षसां तेषां शूर्पणखैवेका दुष्प्रवृत्तिहराभवत्। निग्रहात् स्वसुराप्तानां वधाच्च धनदानुजः रामेण निहितं मेने पदं दशसु मूर्धसु। रक्षसां मृगरूपेण वञ्चयित्वा स राघवौ जहार सीतां पक्षीन्द्र प्रयास क्षणविघ्नितः। तौ सीतान्वेषिणौ गृध्रं लूनपक्षमपश्यताम् प्राणैर्दशरथः प्रीतेरनृणं कण्ठवर्तिभिः। स रावणहृतां ताभ्यां वचसा चष्टमैथिलीम् आत्मनः सुमहत्कर्म व्रणैरावेद्य संस्थितः। तयोस्तस्मिन्नवीभूत पितृव्यापत्तिशोकयोः पितरीवाग्निसंस्कारात् पराववृतिरे क्रियाः। वधनिर्धूतशापस्य कबन्धस्योपदेशतः मुमूर्छ सख्यं रामस्य समानव्यसने हरौ। सहत्वा वालिनं वीरः तत्पदे चिरकाङ्क्षिते धातोस्थान इवादेशं सुग्रीवं सन्न्यवेशयत्। इतस्ततश्च वैदेही मन्वेष्टुं भर्तृचोदिताः कपयश्चेरुरार्तस्य रामस्येव मनोरथाः प्रवृत्तावुपलब्धायां तस्याः सम्पाति दर्शनात् मारुतिः सागरं तीर्णः संसारम् इव निर्ममः। सरलाः श्लोकाः सन्ति। पूर्वस्मिन् वर्गे अस्माभिः 54 इति पर्यन्तं श्लोकाः अधीताः। तौ सीतान्वेषिणौ गृध्रं लूनपक्षम् अपश्यतां प्राणैः दशरथप्रीतेः अनृणं कण्ठवर्तिभिः इति विषयः अस्माभिः दृष्टः। इत्युक्ते रामलक्ष्मणौ जटायुषा सह मिलितवन्तौ इति आशयः। इदानीम् अग्रे गच्छामः। रघुवंशस्य 12 सर्गस्य 55तमः श्लोकः। स रावणहृतां ताभ्यां वचसा चष्टमैथिलीम् आत्मनः सुमहत्कर्म व्रणैरावेद्य संस्थितः। सरलः श्लोकः अस्ति। सः इत्युक्ते जटायुः रामं लक्ष्मणं च सीतायाः विषये उक्तवान् रावणेन तस्याः हरणं कृतमस्ति इति सः विषयं न्यवेदयत् इति अत्र आशयः वर्तते। सः रावणहृतां ताभ्यां वचसा आचष्ट मैथिलीम् आत्मनः सुमहत् कर्म समासः नास्ति शब्दद्वयं सुमहत् कर्म व्रणैः आवेद्य संस्थितः। किं क्रियापदम् आचष्ट। सः आचष्ट। आचष्ट इत्युक्ते उक्तवान् अवदत्। चक्षिङ् व्यक्तायां वाचि इति धातुः अस्ति। चष्टे इति लट्लकारस्य रूपं भवति। अचष्ट इति लङ्लकारस्य रूपं भवति। तत्र आ इति उपसर्गः आ प्लस् अचष्ट आचष्ट अवदत् उक्तवान् इति आशयः। सः इत्युक्ते गृध्रः जटायुः आचष्ट। किम् आचष्ट? रावणहृतां मैथिलीम् आचष्ट। रावणेन सीतायाः हरणं कृतम् इति विषयं सः आचष्ट। रावणहृता इत्यत्र तृतीया तत्पुरुषः रावणेन हृता। मैथिली इत्युक्ते सीता। मिथिलानगरी निवासः अस्याः इत्यस्मिन् अर्थे। नो चेत् मैथिलस्य अपत्यं स्त्री इत्यस्मिन् अर्थे अयं शब्दः सिद्ध्यति। एषा मैथिली रावणेन अपहृता इति सः इत्युक्ते गृध्रः अभाषत अवदत्
इति अत्र आशयः। कस्मै अवदत्? सः ताभ्याम् आचष्ट। ताभ्याम् इत्युक्ते रामाय लक्ष्मणाय च। अत्र क्रिययायम् अभिप्रैति इति नियमेन सम्प्रदानसंज्ञा तदर्थं च चतुर्थी भवति। रामाय इत्युक्ते रामं प्रति, लक्ष्मणं प्रति च सः सीता रावणेन हृता अस्ति इति अवोचत्। कथम् अवोचत्? वचसा, वाण्या, वचनेन, उक्त्या। वचस् इति सकारान्त नपुंसकलिङ्गशब्दः, तस्य तृतीयैकवचनं वचसा। जटायुः स्वस्य वचसा, स्वस्य वचनेन, स्वस्य उक्त्या रामलक्ष्मणाभ्यां, चतुर्थी द्विवचनमस्ति, रामलक्ष्मणाभ्यां रावणेन सीता अपहृता इति उक्तवान् इति प्रथमायाः पङ्क्तेः आशयः। सः ताभ्यां रावणहृतां मैथिलीं वचसा आचष्ट। इदानीं द्वितीयायां पङ्क्तौ सम्पूर्णरूपेण सः इत्युक्ते जटायुः इत्यस्य वर्णनं विशेषणरूपेण कृतमस्ति। कीदृशः सः? जटायुषः वर्णनं कथं क्रियते? आत्मनः सुमहत् कर्म व्रणैः आवेद्य संस्थितः। यथा श्लोके अस्ति तथैव अन्वयः अपि नावश्यकः। आत्मनः सुमहत् कर्म व्रणैः आवेद्य संस्थितः जटायुः। क्रमेण पश्यामः। आत्मनः इत्युक्ते स्वस्य, सुमहत् कर्म इत्युक्ते प्रशंसनीयं कर्म, ग्रेट एक्ट। सुमहत् इति शब्दः सुष्ठु च इदं महत् च विशेषण पूर्वपद कर्मधारय समासेन सिद्ध्यति। सुष्ठु इत्युक्ते उचितं, महत् इत्युक्ते विशालं, ग्रेट इति आशयः, प्रशंसनीयम् इति अर्थः, कर्म इत्युक्ते कृतिः, कार्यं, प्रशंसनीयं कार्यम्। अत्र यथा मया पूर्वमपि उक्तं, सुमहत् कर्म इत्यत्र समासः न वर्तते। किमर्थं न वर्तते? महत् शब्दस्य यदि समासः भवति तर्हि तत्र तस्य महा इति परिवर्तनं भवति। महत् प्लस राजन्, महाराजः, महत् प्लस भाष्यं, महाभाष्यं, महत् प्लस राज्ञी, महाराज्ञी। सर्वेषु अपि लिङ्गेषु महा इति परिवर्तनं भवति, परन्तु अत्र सुमहाकर्म इति नास्ति, सुमहत् कर्म इति अस्ति। अतः अत्र समासः न वर्तते। सुमहत् इति कर्म इत्यस्मात् पृथक् शब्दः अस्ति। आत्मनः सुमहत् कर्म व्रणैः, व्रणः इत्युक्ते वौण्ड्, खड्गस्य प्रहारेण त्वचायां निर्मिता हानिः, निर्मिता क्षतिः, अरुः इति तस्य समानार्थकः शब्दः। व्रणः इत्युक्ते वौण्ड्, अरुः, एतैः व्रणैः आवेद्य, आवेद्य इत्युक्ते उक्त्वा। विद इति दशमगणस्य धातुः अस्ति। धातुपाठे पञ्च भिन्नाः विद इति धातवः सन्ति। अदादिगणे द्वितीये गणे धातुः अस्ति, चतुर्थे गणे दिवादिगणे धातुः अस्ति, षष्ठे गणे तुदादिगणे धातुः अस्ति, सप्तमे गणे रुधादिगणे धातुः अस्ति, तथा च दशमे चुरादिगणे अपि विद इति धातुः अस्ति। अत्र दशमगणस्य विद इति धातुः चेतनाख्यान निवासेषु इति अर्थः। अत्र आख्यान, टू स्पीक, टू इंडिकेट, टू कन्वे, एक्सप्लेन इति अर्थः। तत्र चुरादित्वात् स्वार्थे णिच् प्रत्ययः, तदनन्तरं क्त प्रत्ययः, आवेद्य इत्युक्ते उक्त्वा, निर्दिश्य, व्रणैः आवेद्य। सी द कॉन्फ्लिक्ट। रावणेन सीतायाः हरणं कृतम् इति सः जटायुः वचसा उक्तवान्, परन्तु आत्मनः सुमहत् कर्म, हाउ डिड आई ट्राई टू स्टॉप हिम फ्रॉम एब्डक्टिंग सीता, तत् आत्मनः सुमहत् कर्म व्रणैः आवेद्य. He did not speak it for himself. His wounds, the marks on his body were enough to speak about his parakrama. So व्रणैः आवेद्य, स्वस्य व्रणैः पराक्रमम् उक्तवान्. स्वस्य मुखेन स्वस्य पराक्रमस्य विषये नैव उक्तवान्, तस्य शरीरस्य व्रणाः एव तस्य पराक्रमस्य वर्णनम् अकुर्वन्
इति आशयः। व्रणैः आवेद्य संस्थितः, संस्थितः इत्युक्ते मृतः, सम्यक् स्थितिं प्राप्तः इति अपि अर्थः स्वीक्रियते, परन्तु अस्मिन् सन्दर्भे अमरे अपि अयमेव अर्थः मृतः इति दत्तः अस्ति। अतः अयं जटायुः सीतायाः रावणेन अपहरणं कृतम् इति उक्त्वा स्वस्य व्रणैः अहं तेन सह युद्धं कृतवान् इति अपि निर्दिश्य मृतः जातः। स्वस्य व्रणैः स्वस्य पराक्रमम् उक्त्वा ततः स्वस्य प्राणान् यः त्यक्तवान्, all this is the विशेषण, तादृशः सः इत्युक्ते जटायुः इति अत्र अर्थः। अन्वयः सः ताभ्यां रावणहृतां मैथिलीं वचसा आचष्ट। अंडरस्टैंड दिस, मैथिलीं आचष्ट मीन्स मैथिल्याः विषये आचष्ट इति अर्थः। ततः आत्मनः सुमहत् कर्म व्रणैः आवेद्य संस्थितः इत्युक्ते मृतः जातः। अर्थः जटायुः रामं लक्ष्मणं च रावणेन सीतायाः अपहरणं कृतमस्ति इति वाण्या उक्त्वा ततः स्वस्य व्रणैः एव स्वस्य महान्तं पराक्रमम् उक्त्वा मृत्युं प्राप्तवान्। पुस्तकस्थः अर्थः जटायुः रामलक्ष्मणौ प्रति सीता रावणेन अपहृता इति कथितवान्। सीता अपहरण समये रावणेन सह प्रवृत्ते युद्धे व्रणिताङ्गत्वात् मृतः च इति आशयः। रघुवंशस्य 12 सर्गस्य 55तमः श्लोकः। तयोस्तस्मिन्नवीभूत पितृव्यापत्तिशोकयोः पितरीवाग्निसंस्कारात् पराववृतिरे क्रियाः। इदानीं जटायुः मृत्युं प्राप्तवान्। तदनन्तरं रामलक्ष्मणौ जटायुषः सर्वम् और्ध्वदेहिकम् इत्युक्ते मृत्योः अनन्तरं क्रियमाणम् अग्निसंस्कारादिकं कार्यं कृतवन्तौ इति अत्र आशयः। The shloka is slightly convoluted. It's written in a non-conventional way. So let's see this slowly. आदौ पदच्छेदः। तयोः तस्मिन् नवीभूतपितृव्यापत्तिशोकयोः पितरी इव अग्निसंस्कारात् पराववृतिरे क्रियाः। किं क्रियापदम्? अत्र द्वितीयायां पङ्क्तौ अन्ते अस्ति इदं क्रियापदं ववृतिरे। ववृते, ववृताते, ववृतिरे। वृत इति धातोः लिट् लकारस्य प्रथम पुरुष बहुवचनस्य रूपम् अभवन्, अवर्तन्त, हैपेंड इति अर्थः। किं ववृतिरे? सो व्हाट ऑल हैपेंड? Paraha kriyaha. Understand the way shloka is written. As I mentioned, it's written in a slightly different manner than what we would imagine. So paraha kriyaha vavrutire. Paraha kriyaha. Kriyaha ityukte vidhayaha. Aurdhvadehikam ityadikam. Paraha ityukte uttaraha. Mrityoho anantaram antyavidhayaha. Tadrishaha kriyaha. Paraha kriyaha abhavan. So the Antya Samskaras happened. Not Rama Lakshmana did the Antya Samskara. That is actually the meaning. But the way it is represented is Antya Samskaras happened. Paraha kriyaha vavrutire. Kutra vavrutire? Tasmin vavrutire. तस्मिन् इत्युक्ते जटायुषी ववृतिरे। जटायुषः मृत्योः पश्चात् तस्मिन् उत्तरक्रियाः अभवन् इत्युक्ते रामलक्ष्मणौ जटायुषः उत्तरक्रियाः कृतवन्तौ इति आशयः। जटायुषी इत्युक्ते तस्मिन् काः काः क्रियाः ववृतिरे? पराः क्रियाः इत्युक्ते कीदृश्यः सर्वाः क्रियाः? तत्र कालिदासेन किमुच्यते? अग्निसंस्कारात्।
आरभ्य इति तत्र अध्याहारः करणीयः। अग्निसंस्कारात् आरभ्य, अग्निसंस्कार इति प्रथमः तत्र संस्कारः अस्ति। So as soon as somebody is dead, first the body is burnt and then all other samskaras start. अतः अग्निना संस्कारः, अग्निः इत्युक्ते वह्निः, संस्कारः इत्युक्ते दाहः, अग्नेः साहाय्येन शवस्य दाहः इति प्रथमः सोपानः। यासां क्रियाणां तादृश्यः अन्याः सर्वाः क्रियाः जटायुषि ववृतिरे इति आशयः। इदानीं पश्यामः जटायुषि कथं नो चेत् कीदृशः क्रियाः ववृतिरे। See what Kalidasa says, पितरि इव। पितरि, पितृ इति शब्दस्य सप्तमी एकवचनं। पितरि यथा क्रियाः भवन्ति तथैव जटायुषि अपि क्रियाः अभवन्। कः अर्थः? पुत्रः पितुः अग्निसंस्कारम् अन्याः क्रियाः च यथा करोति तथैव जटायुषः विषये अपि रामलक्ष्मणौ ताः सर्वाः क्रियाः कृतवन्तौ। अत्र अन्यः अपि अर्थः अस्ति। पितुः इत्युक्ते दशरथस्य मृत्युसमये रामः नो चेत् लक्ष्मणः तस्य समीपे नासीत्, द्वौ अपि वने आस्ताम्। इत्युक्ते पितुः अग्निसंस्कारः तत्र भरतेन कृतः, रामेण लक्ष्मणेन वा न कृतः। अतः तादृशः सर्वः संस्कारः यः रामेण वस्तुतः करणीयः, लक्ष्मणेन करणीयः, तादृशः संस्कारः ताभ्याम् इत्युक्ते रामलक्ष्मणाभ्यां जटायुषि अयम् अस्माकं पिता एव अस्ति इति मत्वा कृतः इति आशयः। अतः पितरि इव, just like how the kriyas would happen on father, अग्नि संस्कारात् पराः क्रियाः ववृतिरे. And then after all this discussion, the karta comes, but it's not represented as a karta, it is represented from a sambandha point of view. कस्य क्रियाः ववृतिरे, कस्य इत्युक्ते जटायुषः इति न, जटायुषि क्रियाः ववृतिरे, परन्तु कस्य, so who owned that क्रिया, केन एताः क्रियाः कृताः इति चेत् तयोः, तयोः क्रियाः, the क्रियास् belonged to them. अतः तत्र सम्बन्धरूपेण षष्ठी द्विवचनमस्ति। तयोः इत्युक्ते रामलक्ष्मणयोः क्रियाः अवर्तन्त इत्युक्ते पराः क्रियाः इति रामस्य लक्ष्मणस्य च कृतयः, कृतीस् एक्शन्स् आसन्। रामलक्ष्मणौ जटायुषः और्ध्वदेहिकं कर्म अकुरुताम् इति अत्र आशयः। तयोः क्रियाः ववृतिरे, रामस्य लक्ष्मणस्य च हस्ताभ्याम् इति वक्तुं शक्यते, क्रियाः अभवन् इति आशयः। इदानीम् इतोपि एकः शब्दः अवशिष्टः अस्ति, नवीभूतपितृव्यापत्तिशोकयोः। षष्ठीद्विवचने अयं शब्दः तयोः इत्यस्य विशेषणम्। रामस्य लक्ष्मणस्य च वर्णनं कथं कृतमस्ति, कीदृशः रामः कीदृशः वा लक्ष्मणः, नवीभूतपितृव्यापत्तिशोकः रामः। अतः रामलक्ष्मणयोः इति षष्ठी द्विवचने नवीभूतपितृव्यापत्तिशोकयोः। नवीभूत इत्युक्ते पुनः नूतनरूपेण उत्पादितम्। अत्र च्वी इति तद्धितप्रत्ययः अस्ति। When something earlier is not in that state and then it comes in that state, तादृशं परिवर्तनं दर्शयितुं च्वी इति प्रत्ययः प्रयुज्यते। यथा स्पष्टीभवति इत्युक्ते आदौ स्पष्टं नासीत्, इदानीं स्पष्टं जातं। शुक्लीभवति, आदौ शुक्लं नासीत्, इदानीं शुक्लं जातम्। एवमेव नवीभूतम्, आदौ पितुः मृत्योः दुःखं नूतनं नासीत्, so it's been quite some time,
We all know that towards the end of the Vanavasa, Sita was abducted. So it's been at least 12, 13 years, whatever time is there. So the dukkha of death of Dasharatha is now pretty old. Tat nutanam nasit. परंतु जटायुषः मृत्युं दृष्ट्वा तत् दुःखं पुनः नूतनरूपेण तयोः मनसि उत्पादितम्. आदौ नूतनं नासीत्, इदानीं नूतनम् अभवत्, अतः अनवं नवम् अभवत् इति नवीभूतम् इति शब्दः तत्र कालिदासेन प्रयुक्तः अस्ति. नवीभूतं पितृव्यापत्ति. This is not to be broken as Pitruvya and Apatti. There is no Pitruvya here. In fact, it looks like Pitruvya because this Jatayu can be considered as Pitruvya. But this is not Pitruvya plus Apatti. Pitru Vyapatti. Pituhu Vyapatti. Vyapattiः इत्युक्ते दुर्भाग्यं दुर्दैवम्. अस्मिन् सन्दर्भे मृत्युः इति आशयः. पितुः मृत्योः शोकः. शोकः इत्युक्ते दुःखं, चित्तस्य विकलता. एतादृशः पितृव्यापत्तिशोकः नवीभूतः. सो पितुः मृत्योः दुःखं नवीभूतं यस्य इति बहुव्रीहि समासः. नवीभूतः पितृव्यापत्तिशोकः यस्य सः नवीभूतपितृव्यापत्तिशोकः रामः लक्ष्मणः च. अतः पितुः मृत्योः किञ्चित् विस्मृतं दुःखं यद् इदानीं नूतनं नासीत्, तादृशं पितृसदृशस्य जटायुषः मृत्युना पुनः नूतनरूपेण ययोः मनसोः आगतं तादृशौ रामलक्ष्मणौ. पितृसदृशस्य जटायुषः मृत्युना पितुः मृत्योः स्मरणम् अभवत्. अतः पुनः रामः लक्ष्मणः च शोकं कृतवान् इति आशयः. तादृशौ रामलक्ष्मणौ इति अत्र नवीभूतपितृव्यापत्तिशोकयोः तयोः इति अन्वयः क्रियते. सम्पूर्णमन्वयं पश्यामः. नवीभूतपितृव्यापत्तिशोकयोः तयोः अग्निसंस्कारात् पराः क्रियाः पितरि इव ववृतिरे. So understand now why I was saying this is a little convoluted. नवीभूतपितृव्यापत्तिशोकयोः तयोः इत्युक्ते रामस्य लक्ष्मणस्य च क्रियाः. रामस्य इत्युक्ते रामेण कृता, लक्ष्मणेन कृता क्रिया, अग्निसंस्कारात् आरभ्य पराः क्रियाः. तस्मिन् इत्युक्ते जटायुषि, I forgot that word in the अन्वय, तस्मिन् पितरि इव ववृतिरे. पुनरेकवारं वदामि. नवीभूतपितृव्यापत्तिशोकयोः तयोः अग्निसंस्कारात् पराः क्रियाः तस्मिन् पितरि इव ववृतिरे. अर्थः पितृसदृशस्य जटायुषः मृत्युं दृष्ट्वा स्वस्य पितुः मृत्योः दुःखं ययोः मनसि पुनः उद्भूतं तादृशौ तौ रामलक्ष्मणौ अग्निसंस्कारात् आरभ्य जटायुषः अन्याः अन्तिमाः क्रियाः पितुः क्रियाः इव अकुरुताम्. पुस्तके दत्तः अर्थः. जटायुषः मरणेन रामलक्ष्मणयोः पितृशोकः पुनर्नवीकृतः आसीत्. तौ पितृतुल्ये जटायुषि विषये अग्निसंस्कारादिकाः सर्वाः अपरक्रियाः कृतवन्तौ. पितुः तु अन्तिमसमये तौ तदन्तिके तस्य समीपे न स्तः. अग्निसंस्कारादिक्रियाः न ताभ्यां निवर्तिताः. अतः तत्तुल्ये तत्सर्वं निवर्तितमिव इति पुस्तकस्थः अर्थः.
रघुवंशस्य 12 सर्गस्य 57तमः श्लोकः वधनिर्धूतशापस्य कबन्धस्योपदेशतः मुमूर्छ सख्यं रामस्य समानव्यसने हरौ। इदानीं रामेण सुग्रीवेण सह सख्यं कृतम् इति अस्य श्लोकस्य आशयः. So Kalidasa has cut off some middle part, like for example, they were searching Sita, they met Shabari and so on. So that's a good story in Ramayana, but Kalidasa has cut it off completely. Now in this shloka, he explains that Rama meets Sugriva. Vishamaha. वधनिर्धूतशापस्य कबन्धस्य उपदेशतः मुमूर्छ सख्यं रामस्य समानव्यसने हरौ. किं क्रियापदं? मुमूर्छ. मूर्छ इति तत्र धातुः. Now in most of the cases मूर्छ is used in the sense of fainting, losing consciousness. मूर्छा आगच्छति इति आशयः. परन्तु मूर्छ इति धातोः धातुपाठे अर्थद्वयं दत्तमस्ति. मोह and samuchhraya. So moha is that losing consciousness, fainting and so on. Samuchraya is वृद्धिः, अत्युन्नतिः. अयम् अर्थः अत्र अस्मिन् श्लोके प्रयुक्तः अस्ति. अतः मुमूर्छ इत्युक्ते not fainted परन्तु प्रवृद्धं, दृढीभूतं, घनीभूतं, अवर्धत इति आशयः. मूर्छ इति धातोः लिट् लकारस्य प्रथमपुरुषस्य एकवचनमस्ति. वृद्धिं गतं जातं, प्रवृद्धं. किं मुमूर्छ? सख्यं मुमूर्छ. मित्रता सौहार्दम् अवर्धत इति आशयः. सख्यं, सख्युः भावः, सख्यं मित्रता इति आशयः. कस्य सख्यम् अवर्धत? रामस्य. रामस्य सख्यं मुमूर्छ. कस्य विषये? समानव्यसने हरौ. हरौ सख्यम अवर्धत. Rama's friendship increased in Hari. विषय सप्तमी अस्ति. हरेः विषये इति अर्थः. Now who is Hari? Hari इत्युक्ते कपिः, वानरः. हरि इति शब्दस्य बहवः अर्थाः संस्कृते सन्ति. This is actually a very good word for you to tease somebody. If you want to call somebody a monkey or if you want to call somebody a manduka, you can call him Hari, and if he doesn't know what Sanskrit is, he'll be very happy that you're calling him God. So Hari शब्दस्य अनेके अर्थाः सन्ति. सर्पः, सिंहः, विष्णुः, सूर्यः, चन्द्रः, वायुः, यमः, इन्द्रः, किरणः, अश्वः, शुकः, वानरः, मण्डूकः, कपिलवर्णः इति बहवः अर्थाः सन्ति. अत्र अस्मिन् श्लोके हरिः इत्युक्ते कपिः, वानरः, हरौ सख्यं मुमूर्छ इति विषयसप्तमी. हरेः विषये सख्यं मुमूर्छ इत्युक्ते हरेः सन्दर्भेण हरिणा सह सख्यम् अवर्धत. कस्य? रामस्य. कीदृशः अयं हरिः? समानव्यसनः. व्यसनम् इत्युक्ते संकटं, दुःखम्, आपद्, विपद्. समानं व्यसनं यस्य. So both of them had same problems. सुग्रीवस्य रामस्य च दुःख समानम् आसीत्. रामस्य भार्या रावणेन हृता आसीत्. सुग्रीवस्य राज्यं वालिना लुण्ठितम् आसीत्. अतः उभौ अपि समदुःखिनौ आस्ताम्. अतश्च परस्परं साहाय्यं कृत्वा परस्परं दुःखस्य नाशं कर्तुं शक्नुमः इति विचिन्त्य रामः सुग्रीवेण सह सख्यं कृतवान्, मित्रतां कृतवान् इति आशयः. रामस्य समानव्यसने हरौ सख्यं मुमूर्छ इति द्वितीयायाः पङ्क्तेः अर्थः. कदा मुमूर्छ, कदा अवर्धत
इति प्रथमायां पङ्क्तौ तत्र कथाभागः दीयते। उपदेशतः, उपदेशं श्रुत्वा, कथनं हितवाक्यं मार्गदर्शनं श्रुत्वा। कस्य उपदेशं श्रुत्वा? कबन्धस्य. So there is this storyline. There was some Gandharva, I think Vishwavasu, and some Rishi gave sharper to this Vishwavasu that he will turn into a demon, into a Rakshasa called Kabandha. And it was this Kabandha that Rama killed while he was searching for Sita. And on getting killed, essentially that Shapa vanished. This Vishwavasu went back to his Gandharva form, and then he guided Rama. He told that if you go and meet Sugriva, if you take his help, it will be easier for you to find Sita. So, Kabandhasya Upadeshatah. Kabandhah ityakhyah kaschan rakshasah asit. तस्य उपदेशम् अनुसृत्य रामः सुग्रीवेण सह सख्यं कृतवान्। कीदृशः अयं कबन्धः? वधनिर्धूतशापः। वधनिर्धूतशापस्य इति षष्ठी एकवचनं, कबन्धस्य इत्यस्य विशेषणं। वधनिर्धूतशापः कबन्धः। वधा इत्युक्ते हननं, घातः. Remember, I have told you earlier, you should not use the word hatya. You should use either hananam or ghataha or vadaha. So vadaha ityukte ghataha, nirdhutaha ityukte nashtaha, khanditaha. Ramena तस्य वधः कृतः, अतः तस्य शापः नष्टः जातः इति आशयः। वधेन निर्धुतः, वधस्य कारणेन निर्धुतः, वधनिर्धुतः शापः, शापः कर्स, दुरेषणा। वधेन निर्धुतः वधनिर्धुतः, वधनिर्धूतः शापः यस्य, सः वधनिर्धूतशापः कबन्धः। यथा मया उक्तं, विश्वावसुः इत्याख्यः कश्चन गन्धर्वः कस्यचित् ऋषेः शापेन कबन्धः इत्याख्यं राक्षसरूपं प्राप्नोत्। सः राक्षसः रामेण हतः मृत्योः समये स्वस्य गन्धर्वरूपं पुनः प्राप्य विश्वावसुः रामं सुग्रीवस्य विषये उक्तवान्। किम् उक्तवान्? सः समदुःखी अस्ति, तेन सह सौहार्दं कुरु, तेन सह सख्यं कुरु इति सः सूचयितवान्। तस्य कथनम् अनुसृत्य रामः सुग्रीवेण सह मित्रताम् अकरोत्। इत्युक्ते समानव्यसने हरौ सख्यं मुमूर्छ इति आशयः। अन्वयं पश्यामः। वधनिर्धूतशापस्य कबन्धस्य उपदेशतः रामस्य समानव्यसने हरौ सख्यं मुमूर्छ। अर्थः स्वेन कृतेन वधेन, स्वेन इत्युक्ते रामेण, अग्रे आगमिष्यति। स्वेन कृतेन वधेन यः शापमुक्तः जातः, तस्य कबन्धस्य कथनम् अनुसृत्य यस्य दुःखं स्वस्य दुःखस्य सदृशमासीत्, तादृशेन सुग्रीवेण सह रामः मित्रतां कृतवान्। पुस्तकस्थः अर्थः, सीतान्वेषणाय गच्छन्तौ तौ रामलक्ष्मणौ मध्ये मार्गं कबन्धनामानं राक्षसं जघ्नतुः, द्विवचनमस्ति। वधेन शापनिर्मुक्तः कबन्धः रामाय समानदुःखं सुग्रीवम् आख्याय तेन सह मैत्रीकार्या इति उक्तवान्। रामः अपि सुग्रीवं मित्रम् अकरोत् इति आशयः। रघुवंशस्य 12 सर्गस्य 58तमः श्लोकः। सहत्वा वालिनं वीरः तत्पदे चिरकाङ्क्षिते, धातोः स्थान इवादेशं सुग्रीवं सन्न्यवेशयत्। पुनरेकवारं सरलः श्लोकः। वालिनं हत्वा सः सुग्रीवाय तस्य राज्यम् अददात् इति आशयः। सः हत्वा वालिनं वीरः तत्पदे चिरकाङ्क्षिते, धातोः स्थाने इव आदेशं सुग्रीवं
sanyaveshayat. Kalidasa tries to show off some of his grammar knowledge. Interesting aspect. Let's see. Kim kriyapadam? Sanyaveshayat. अस्थापयत् संस्थापितवान् इति अर्थः. सम उपसर्गपूर्वकः नि उपसर्गपूर्वकः विश प्लस णिच प्लस लंग अवेशयत्. सम प्लस नि प्लस विश प्लस णिच एंड लंग लकार प्रथम पुरुष एकवचनम सन्न्यवेशयत् संस्थापितवान् अस्थापयत् इति अर्थः. सः इत्युक्ते रामः सुग्रीवं तत्र राज्ये राजस्वरूपेण स्वामिरूपेण अस्थापयत् इति आशयः. सः इत्युक्ते रामः तस्य किं विशेषणं? वीरः शूरः पराक्रमी रामः सुग्रीवं तत्पदे. तत्पदे इत्युक्ते तस्य स्थाने. तस्य इत्युक्ते वालिनः स्थाने. मूलरूपेण तत्र वाली राज्यस्य अधिपतिः आसीत्. तस्य स्थले तस्य स्थाने तं वालिनं हत्वा रामः सुग्रीवं संन्यवेशयत्. तत्पदे इत्युक्ते तस्य पदे. पदम् इत्युक्ते स्थानं राज्यं. कीदृशमस्ति तत्पदं? चिरकाङ्क्षितं बहुकालात् काङ्क्षितम् ईप्सितं वाञ्छितं. चिरं नो चेत् चिरेण अव्ययमस्ति. काङ्क्षितम् इत्युक्ते ईप्सितं. चिरेण काङ्क्षितं चिरं काङ्क्षितम् इति चिरकाङ्क्षितं तत् स्थानम् इत्युक्ते स्वामित्वं. तत्र रामः सुग्रीवं संस्थापितवान्. यस्य पदस्य सुग्रीवेण बहुकालात् इच्छा कृता आसीत् तादृशे पदे रामः सुग्रीवं समस्थापयत् इति अर्थः. कदा सुग्रीवं सः सन्न्यवेशयत्? वालिनं हत्वा. वालिन् इति सुग्रीवस्य बन्धुः अग्रजः. वालिन् इति नकारान्तं प्रातिपदिकं प्रथमैकवचनं वाली. कथम् अयं शब्दः सिद्ध्यति इति चेत् वस्तुतः बाली इति अस्ति. बालः इत्युक्ते केशः. सुन्दराः बालाः अस्य सन्ति. सः बाली. परन्तु वकार बकारस्य अभेदं मत्वा वाली इति शब्दः तस्यैव नामरूपेण रूढः जातः. अतः अयं वाली नो चेत् बाली तं हत्वा तस्य घातं कृत्वा तस्य हननं कृत्वा रामः सुग्रीवं तत्पदे इत्युक्ते वालिनः पदे समस्थापयत्. कथं सन्न्यवेशयत्? धातोः स्थाने आदेशम् इव. व्याकरणे बहुषु स्थलेषु कश्चन मूलः धातुः अस्ति. तस्य स्थाने आदेशः विधीयते. यथा अस् इति धातुः अस्ति. अस्ति स्तः सन्ति इति रूपाणि भवन्ति. परन्तु लृट् लकारे इत्युक्ते भविष्यत्काले भविष्यति भविष्यतः भविष्यन्ति इति रूपाणि भवन्ति. नो चेत् क्त प्रत्ययस्य प्रयोगं कुर्मश्चेत् अस प्लस् क्त इति भूत इति भवति. इत्युक्ते अस इति धातोः भू इति अन्यः धातुः आदेशरूपेण विधीयते. तथैव ब्रू इति धातोः स्थाने कुत्रचित् वच. ब्रू प्लस् क्त्वा बिकम्स् उक्त्वा. अतः वच इति धातुः आदेशरूपेण विधीयते. अतः व्याकरणस्य सूत्रैः धातोः स्थाने यथा आदेशः विधीयते तथैव वालिनः स्थाने रामः सुग्रीवं संस्थापितवान् इति अस्य श्लोकस्य अर्थः. As I said, very simple श्लोक. अन्वयं पश्यामः. सः वीरः वालिनं हत्वा चिरकाङ्क्षिते तत्पदे सुग्रीवं धातोः स्थाने आदेशम् इव सन्न्यवेशयत्. पराक्रमी रामः वालिनः वधं कृत्वा तस्य स्थाने तत्स्थानं बहुकालात् इच्छन्तं सुग्रीवं तथैव समस्थापयत् यथा व्याकरणस्य सूत्रं धातोः स्थाने आदेशं स्थापयति. पुस्तके दत्तः अर्थः. यथा व्याकरणशास्त्रे
Asterbhuhu, that's a sutram in Vyakarana. Asa getting converted to bhu, the Panini Sutra is Asterbhuhu. Yatha Vyakarana Shastre Asterbhuhu ityadina अस धातोः स्थाने भू धातोः आदेशः विधीयते तथैव रामः वालिनं हत्वा तस्य स्थाने सुग्रीवं स्थापयामास इति आशयः। रघुवंशस्य 12 सर्गस्य 49तमः श्लोकः। इतस्ततश्च वैदेहीमन्वेष्टुं भर्तृचोदिताः कपयश्चेरुरार्तस्य रामस्येव मनोरथाः। इदानीं सुग्रीवः राज्यं प्राप्तवान्, अतः सः सर्वान् कपीन् सर्वान् वानरान् आदेशं दत्तवान् सर्वासु दिक्षु गत्वा सीतायाः अन्वेषणं कुरुत इति। सः एव अत्र आशयः अस्मिन् श्लोके वर्तते। इतस्ततः च वैदेहीम् अन्वेष्टुं भर्तृचोदिताः कपयः चेरुः आर्तस्य रामस्य इव मनोरथाः। किं क्रियापदं? चेरुः, चचार चेरतुः चेरुः। चर इति धातोः लिट् लकारस्य प्रथमपुरुष बहुवचनम् अचरन्, इतस्ततः अभ्रमन् अगच्छन् इति आशयः। के चेरुः? कपयः, वानराः, कपिप्लवङ्गप्लवग शाखामृगवलीमृगाः इति अमरकोशस्य पङ्क्तिः अस्ति। कपिः इत्युक्ते वानरः, कपयः इत्युक्ते वानराः, ते अभ्रमन्। कुत्र अभ्रमन्? इतस्ततः, अत्र तत्र, here and there, सर्वासु दिक्षु. I have given some sutras and derivation. This is only if you are interested, not required for your exam. Atra tatra te abhraman. Basically, they ran around in all the directions. Kidrishaha ete kapayaha bhartruchoditaha. Bhartru ityukte swami, raja, अधिपतिः। चोदित इत्युक्ते प्रेषितः, आदिष्टः। सुग्रीवेण सर्वासु दिक्षु ते प्रेषिताः, नो चेत् ते गच्छन्तु इति प्रेरिताः, आदिष्टाः, तादृशाः। तृतीया तत्पुरुषः अस्ति, भर्त्रा चोदिताः तादृशाः कपयः इतस्ततः चेरुः। सुग्रीवस्य आज्ञाम् अनुसृत्य एते वानराः सर्वासु अपि दिक्षु अभ्रमन्। किमर्थम् अभ्रमन्? वैदेहीम् अन्वेष्टुं। सरला पङ्क्तिः, सीतायाः अन्वेषणार्थम्। एते सर्वे सीतायाः अन्वेषणार्थम् इतस्ततः अभ्रमन्। Now comes an interesting upama. Vanaraha kidrisham abhraman. How is that roaming around of the Vanaras being described? Artasya ramasya manorathaha iva. Artaha ityukte virahena piditaha. So Rama was pidita, trasta. Kimartham? Sitayaha virahaha asit. And therefore Rama's thoughts were traveling almost in every possible direction. Direction is the mental direction. What all can be done to bring Sita back? All possible alternatives, choices, his mind was exploring. So his mind was running in almost every direction, trying to find out every possible solution. In the same way, the Vanaras also ran in all the directions. So a mental running versus the actual physical running, that comparison has been done. Kidrishaha abhraman artasya ramasya manorathaha iva. Artaha ityukte piditaha, manorathaha ityukte kamabhavaha, ichha, vicharaha. मनोरथः इति शब्दस्य समासविग्रहः कथमस्ति पश्यामः। मनोरथ
इति शब्दस्य अर्थः विचारः, द थॉट। मनः रथः यस्य, षष्ठ्यर्थ बहुव्रीहि अस्ति। So the thoughts, they mount themselves on the mind, they travel everywhere with help of mind. सर्वे विचाराः सर्वाः इच्छाः मनः एव आरुह्य गच्छन्ति। द्वितीय एकवचनमस्ति, मनः एव आरुह्य गच्छन्ति। अतः एतेषां विचाराणाम् एतासाम् इच्छानां मनः इति रथः अस्ति इति आशयः। मनोरथः इत्युक्ते विचारः, इत्यस्मिन् अर्थे मनः रथः यस्य सः इति विग्रहः दीयते। नो चेत् मनोरथः मनः इत्यस्मिन् अर्थे अपि प्रयुज्यते। मनः रथः इव, मनः एव सर्वासु दिक्षु भ्रमति, धावति, वेगेन गच्छति, तस्य वेगः रथसदृशः अस्ति। अतः मनः रथः इव इति अपि वक्तुं शक्यते। अनेन प्रकारेण सीतायाः विरहेण पीडां प्राप्तवतः रामस्य मनः सीतायाः अन्वेषणस्य उपायं ज्ञातुं सर्वेषु विषयेषु इतस्ततः यथा भ्रमत् आसीत् तथैव वानराः अपि सीतायाः अन्वेषणार्थं वने इतस्ततः अभ्रमन् इति आशयः। अन्वयं पश्यामः। भर्तृचोदिताः कपयः च, so इतस्ततः च can be used as a connection from the previous shloka. भर्तृचोदिताः कपयः च वैदेहीम् अन्वेष्टुम् इतस्ततः आर्तस्य रामस्य मनोरथाः इव चेरुः। सुग्रीवस्य आदेशम् अनुसृत्य सर्वे वानराः सीतायाः अन्वेषणार्थं सर्वासु अपि दिक्षु तथैव अभ्रमन्, यथा सीतावियोगेन पीडितस्य रामस्य विचाराः भिन्नान् उपायान् अन्वेष्टुम् इतस्ततः अभ्रमन्। पुस्तके दत्तः अर्थः। सुग्रीवेण प्रेरिताः कपयः सीतामन्वेष्टुं प्रवृत्ताः मदनातुरस्य रामस्य मनोभावाः इव इतस्ततः अचरन् इति। रघुवंशस्य 12 सर्गस्य 6तमः श्लोकः। प्रवृत्तावुपलब्धायां तस्याः सम्पाति दर्शनात् मारुतिः सागरं तीर्णः संसारम् इव निर्ममः। अगेन वेरी सिंपल श्लोक। इदानीं मारुतिः सागरम् उत्तीर्य लंकां प्राविशत् इति आशयः। प्रवृत्तौ उपलब्धायां तस्याः सम्पाति दर्शनात् मारुतिः सागरं तीर्णः संसारम् इव निर्ममः। That last pada is upama. Rest of this is a very simple shloka. पश्यामः। अत्र वस्तुतः क्रियापदं नास्ति, परन्तु क्तान्तं पदं क्रियापदसदृशम् अत्र प्रयोक्तुं शक्यते। तीर्णः, उदलङ्घत्, अतरत्, क्रॉस्ड and went on the other side. थ्रू इति धातोः कर्तरि क्तः अस्ति. So कर्ता will come in प्रथमा। मारुतिः तीर्णः, हनुमान्, आञ्जनेयः। किं तीर्णः? सागरम्। So simple वाक्य। मारुतिः सागरं तीर्णः, हनुमान् समुद्रम् अतरत्। कदा सः सागरं तीर्णः? तस्याः प्रवृत्तौ उपलब्धायाम्। तस्याः इत्युक्ते सीतायाः। प्रवृत्ति, not habit, प्रवृत्ति इत्यस्य अर्थः वार्ता। अमरकोशे उच्यते वार्ता प्रवृत्तिर्वृत्तान्तः उदन्तः स्याद् अथाभयः। सो उदन्त, वृत्तान्त, प्रवृत्तिः, वार्ता समानार्थकाः शब्दाः। इन्फर्मेशन, न्यूज। तस्याः सीतायाः विषये वार्तां श्रुत्वा उपलब्धायां, प्राप्तायां, प्रवृत्तौ उपलब्धायाम् इति सति सप्तमी अस्ति। यदा प्रवृत्तिः इत्युक्ते यदा वार्ता उपलब्धा अभवत् तदा प्रवृत्तौ उपलब्धायां मारुतिः सागरं तीर्णः।
यदा सीतायाः विषये सः किञ्चित् अधिकम् अवगतवान्, सीता कुत्र अस्ति इत्यस्मिन् विषये सः ज्ञातवान्. So he was not randomly exploring. He got that information that Sita has been taken, abducted by Ravana, and Ravana is in Lanka. So he crossed the ocean. Kena iyam varta datta. So how did he get that information? Sampati darshanat. Sampatehe darshanam. Sampati is the elder brother of Jatayu. Jatayushaha agrajaha Sampatihi. हनुमान यदा सीतान्वेषणार्थं भ्रमन् आसीत् तदा मार्गे सः सम्पातिना सह अमिलत्. So obviously Sampati knew that Jatayu tried to stop Ravana. Jatayu was killed in that whole process. अतः रावणेन सीतायाः अपहरणं कृतम् इति सम्पातिः हनुमन्तम् उक्तवान्. सम्पातेः मुखात् इमां वार्तां श्रुत्वा लङ्कां गन्तुं हनुमान् समुद्रम् अतरत्. So what is the full अन्वय? सम्पाति दर्शनात् तस्याः प्रवृत्तौ उपलब्धायां मारुतिः सागरं तीर्णः इति कथाभागः. इदानीम् उपमा अस्ति. कथं तीर्णः? निर्ममः संसारम् इव. निर्ममः इत्युक्ते योगी पुरुषः, स्थितप्रज्ञः, यस्य मोहः, यस्य ममता नष्टा जाता, निर्गतम मम यस्य सः. मम is not षष्ठी एकवचनम, it is an अव्यय with the same meaning. मम इति अव्ययम् अस्ति. मम इति भावः, तत् ममत्वं यस्य नष्टं जातं, यः योगी अस्ति सः संसारं तरितुं शक्नोति. सो सामान्याः जनाः जन्मनः अनन्तरं मृत्युः, मृत्योः अनन्तरं जन्म इति चक्रे सन्ति. परन्तु निर्ममः, यस्य मोहः नष्टः, नष्टो मोहस्मृतिर्लब्धा इत्यादिकं, तादृशः मनुष्यः एतं संसारं, दुःखलोकं, भवलोकं, जन्म मृत्युचक्रं भित्त्वा मोक्षपदं प्राप्नोति. तादृशः निर्ममः यथा संसारं तरति, यथा निर्मोहः मनुष्यः दुःखादीन् तरति, तथैव हनुमान् सागरं तीर्णः. What is the meaning of this upama? This particular upama shows the unbelievable complexity of that task. सामान्याः मनुष्याः भवसागरं तरितुं न शक्नुवन्ति. केवलम् असामान्यः मनुष्यः एव जन्म मृत्योः चक्रं भित्तुं शक्नोति. अतः अनया उपमया कालिदासेन हनुमतः अपि तादृशम् अनन्यसाधारणत्वं निर्दिष्टम्. So Hanuman was not a normal entity, not a normal kapi, vanara. He was beyond what anybody can imagine. Just like it is extremely difficult or next to impossible for a normal person to cross this particular Bhavasagara, exactly in the same way, it was not possible for anybody else to cross that ocean. Tadrisham karyam Hanumata krutam iti atra ashayah. अन्वयः सम्पाति दर्शनात् तस्याः प्रवृत्तौ उपलब्धायां मारुतिः निर्ममः संसारम् इव सागरं तीर्णः. अर्थः जटायुषः अग्रजं सम्पातिं मिलित्वा तस्मात् सीतायाः विषये वार्तां प्राप्य हनुमान् सागरं तथैव अतरत् यथा निर्मोहः मनुष्यः भवसागरं तरति. पुस्तकस्थः अर्थः सम्पातिः नाम जटायुषः ज्येष्ठः भ्राता. तस्य मुखतः सीतायाः वृत्तान्ते ज्ञाते हनुमान् निस्पृहः संसारम् इव सागरं तीर्णः इति आशयः.